यस्मात् सर्वं समत्पन्नं चराचरमिदं जगते इदन्नमो नडेजाय तस्मै कारुण्यमूर्तये नमः सभाभ्यः सभापतिभ्यश्च वो नमः सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति परिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणमाज्ञेयं विश्वात्मानं परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्यानन्नारायणः परः यस्य किञ्चित् जगत् सर्वं दृश्यते श्रूयते वा अन्तर्बहिश्चरत् सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविगं समुद्रेन्द्रं विश्वशम्भुवम् पद्मकोशप्रतीकाशकं हृदयं चापितोमुखम् अतो निश्यामि दश्यान्तेनाभ्याम् प्रतिष्ठति ज्वालमालाकुलं भागे विश्वस्यायतनं महते चन्द्रजगो शिलाविस्सुलम्पत्याकोशरन्निभम् तस्यान्ते सुजगो सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वासिर्विश्वतोमुखः स्तोत्रभक्तिवदन् द्रष्टन्नाहारमजरः कविः दिव्यगौतमदशायीरस्मयस्य सिरन्दरः सन्दावैदि स्वन्देहमापादमस्तकः तस्य मध्ये वह्निशिखा अनीयोर्ध्वायवसितः नीरदो यदमध्यस्था विद्युल्लेखे भवाश्वरा नीवारशोकवद्यन्ती वीरावासुष्टनूपमा तस्याः शिखाया मध्ये परमात्मा व्यवसितः स ब्रह्मर्षिवत्सहरिश्वेन्द्रस्योऽक्षरः परमस्वराट् हृदयं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेदं विरूपाक्षं विश्वरूपाय नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्विरं वीर्याणि प्रवोचं यः पार्थिवानि विमेरदागुं श्रियोऽस्कमायुत्तरगुं सहस्रं विचक्रमाणस्त्रेदोरुगायः तदस्य प्रियमभिवादोऽस्याम् नरो यत्र देवयवो वदन्ति पुरक्रमस्य जयमन्दरिता विष्णोः पदे परमे मध्वोत्सः प्रदक्षिष्णस्तवदे वीर्याय निर्गोणभीमः कुजरोगिरिष्टाः यस्योनिषत्रिष विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वा परोमात्र्या धनुवावृधान मले महित्वमण्डोष्णवन्ति द्वेदे विद्मकर्षयविद्या विष्णो देवत्वम् परमस्य वित्से विचक्रमे पृथिवीमेषयेताम् क्षेत्राय विष्णुर्मणजेतदस्यन् द्विवासोऽस्य गीरयोजनासः उरक्षदिगं दुदिनिमाचकार त्रिदेव पृथिवीमेषयेताम् विचक्रमे सुदक्षसंहित्वा प्रविष्णुरस्तवीयान् त्वेषकृष्यस्य विष्णोर्राटमधिविष्णोर्विष्णमधिविष्णोऽस्यप्ते स्वविष्णोर्योरधिविष्णो ध्रुवमधिविष्णुवेत्वा नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् यस्मात् सर्वं समत्पन्नं चराचरमिदं जगते इदं नमो नडेजाय तस्मै कारुण्यमूर्तये नमः सभाभ्यः सभापतिभ्यश्च वो नमः।